नमस्कारः मित्राणि। संस्कृतसप्ताहस्य द्वितीयदिनस्य शुभाशयाः। अद्य वयं कानिचन सरलसंस्कृतवाक्यानाम् अभ्यासं कुर्मः। देवालयस्य पुरतः वृक्षः अस्ति। गृहस्य पुरतः देवालयम् अस्ति। मम पुरतः द्वारम् अस्ति। देवालयस्य पृष्ठतः कूपः अस्ति। मम पृष्ठतः भित्तिः अस्ति। देवालयस्य वामतः गोशाला अस्ति। मम वामतः आसन्दः अस्ति। देवालयस्य दक्षिणतः नदी अस्ति। मम दक्षिणतः वातायनम् अस्ति। मम उपरि आकाशः अस्ति। मम उपरि व्यजनमस्ति। मम अधः भूमिः अस्ति। आसन्दस्य अधः कन्दुकम् अस्ति। उत्पीठिकायाः उपरि पुस्तकम् अस्ति। पुनः नूतनविषयं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं नमस्कारः। पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।